बृहस्पतिकृत श्रीसूर्यकवचम्। बृहस्पतिरुवाच इन्द्र शृणु प्रवक्ष्यामि कवचं परमाद्भुतम् यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्नभीया याति सन्निधिम् यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमाः शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परशिष्याय दत्त्वा मृत्युमवाप्नुयात् जगद्विलक्षणस्यास्य कवचस्य प्रजापतिः ऋषिश्चन्दश्च गायत्री देवो दिनकरः स्वयं व्याधिप्रणाशे सौन्दर्ये विनियोगः प्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं श्रीसूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रः कपालं मे सदावतु ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम् चक्षुर्मे पातु सूर्यश्च तारकञ्च विकर्तनः भास्करो मे धरं पातु दन्तान् दिनकरः सदा प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च मिहिरश्च सदा स्कन्दे झङ्गे पूषा सदावतु वक्षः पातु रविः शश्वन्नाभिं सूर्यः स्वयं सदा कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा ब्रध्नः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्गं पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरं जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभं पुरा दत्तं च मनवे पुलस्तैन्न तु पुष्करे मया दत्तं च तुभ्यं तद्यस्मै कस्मै न देहि भोः व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवानरोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्षहविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचमज्ञात्वा यो मूढो भास्करं यजेत् दशलक्षप्रजप्रोऽपि मन्त्रसिद्धिर्न जायते इति श्रीब्रह्मवैवर्ते महापुराणे गणपतिखण्डे 19विंशोऽध्याये बृहस्पतिकृत श्रीसूर्यकवचम्।